तो लचलती मुकम मुकम करो तिवाचालम पंगुम लंघयते गिरिं यत् कृपातमहं वन्दे परमानंद माधव। मुकम करोति वाचालं पंगुं लंघयते गिरिं यत् कृपातमहं वन्दे परमानंद माधवम्। प्रियांशः छात्राः, इतः पूर्वं भवद्भिः सर्वैः प्रौढमनोरमा ग्रन्थः पठ्यते। तत्र अन्ते तावत् किमपि विशिष्टं व्याख्यानं भवेत्, तदर्थं अर्थवत् परिष्कारं आदाय भवतां समेषां समक्षं किञ्चित् प्रतिपादयितुम् इच्छामि। यतो हि शास्त्रं कथं गभीरम् अस्ति इति इदानीं भवन्तः द्रष्टुं शक्नुवन्ति। एकम् अर्थवत्त्वम् आदाय कथं विचाराः चलन्ति इति इदानीं भवन्तः द्रष्टुं शक्नुवन्ति। तदर्थं शास्त्रस्य गाम्भीर्यं कीदृशमस्ति। यत्र कुत्रापि गच्छन्ति भवन्तः, यत्र कुत्रापि चिन्तयन्ति, तत् तस्यैव तावत् समाप्ति नास्ति, अन्तं कुत्र अस्ति इति ज्ञातुं न शक्यते। इतः पूर्वम् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रम् अधीतमेव मनोरमायां। तत्र ये प्राचीनाः वैयाकरणाः सन्ति, भट्टोजिदीक्षितप्रभृतयः ये सन्ति प्राचीनाः वैयाकरणाः, तेषां मते पूर्वसूत्रे पृथक् अर्थवत्त्वं स्वीक्रियते, उत्तरसूत्रे अपि अर्थवत्पदस्य निवृत्तिः जायते। उत्तरसूत्रे यद् अर्थवत्त्वम् अस्ति तद् अर्थवत्त्वं पृथक् अस्ति। तर्हि एतादृशः पूर्वपक्षः आगच्छति। सर्वप्रथमस्तावत् सर्वैः ध्यातव्यम्, एतादृशः पूर्वपक्षः आगच्छति कि अर्थोद्धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रे प्राचीनैः पूर्वसूत्रे कीदृशम् अर्थवत्त्वं गृह्यते इति प्रथमः पूर्वपक्षः। प्राचीनैः पूर्वसूत्रे कीदृशम् अर्थवत्त्वं स्वीक्रियते, तर्हि उच्यते प्राचीनैः पूर्वसूत्रे वृत्तिमत्त्वम् अर्थवत्त्वं स्वीक्रियते। वृत्तिमत्त्वं वृत्तिर्नाम शक्तिलक्षणान्यतरूपा, शक्त्या लक्षणया बोधितः यः अर्थः तस्य अर्थस्य बोधकत्वं यत्र तिष्ठति तदेव तावत् अर्थवत्पदं, तस्य प्रातिपदिकसंज्ञा विधीयते। वृत्ति अर्थात् शक्तिलक्षणान्यतररूपा, सादृश्येन अर्थबोधकत्वं चेत् तर्हि अर्थवत्त्वम् अस्माभिः न स्वीक्रियते। यथा गवित्यम् आह इत्यत्र गो इत्यस्य अर्थवत्त्वं नास्ति, सादृश्या अर्थवत्त्वं तत्र जायते। अभेदानुकरणम् अस्ति, अभेदानुकरणं यदा जायते तदा सादृश्येन अर्थवत्त्वम् आगच्छति, शक्त्या लक्षणया वा अर्थवत्त्वं नास्ति। अतः वृत्तिवत्त्वरूपम् अर्थवत्त्वं गवित्यम् आह इति गो इति गवित्यम् आह इति एतद् घटक यद् घटकः अर्थात् अवयवः यः गो इति वर्तते तत्र अर्थवत्त्वं सादृश्येन वर्तते शक्त्या लक्षणया वा नास्ति। अस्मात् कारणात् अर्थवत्त्वाभावात् प्रातिपदिकसंज्ञा न जायते, अभेदानुकरणं यदा भवति। पुनः उत्तरसूत्रे प्राचीनैः कीदृशम् अर्थवत्त्वं स्वीक्रियते, तर्हि उच्यते एकार्थीभावेन लौकिके द्वितीयः पूर्वपक्षः आगतः, उत्तरसूत्रे प्राचीनैः कीदृशम् अर्थवत्त्वं स्वीक्रियते।
तदानीम उत्तरम आगच्छति एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्वम अर्थवत्वम स्वीक्रियते। एकार्थी जतो ही कृदन्ते तद्धितान्ते समासे च एकार्थी भाव रूपः अर्थ विद्यते कश्चन समासे खलु भिन्नैव शक्ति पंकज शब्दवत् इति नियमानुसारेण काचित् विशिष्टा शक्ति वर्तते तया शक्त्या विशिष्ट शक्त्या अर्थबोधो जायते तत्र प्रकृतिः अर्थ नास्ति यथा कृदन्त अस्ति पाचक इति पाचक इति पदम अस्ति तर्हि पच इत्यस्य अर्थः नास्ति डबुल प्रत्ययस्य स्वतंत्र अर्थः नास्ति पाचक इत्यत्र विशिष्टा काचित् शक्ति वर्तते यया शक्त्या पाककर्तृरूपः अर्थः बोध्यते। पाककर्तृ पाचक पाचक पदनिष्ठ वृत्तिज्ञानादि पाचक पदनिष्ठ वृत्तिज्ञानाधीनः कश्चन उपस्थितः अर्थः भवति तस्यैव बोधो भवति क स च अर्थः कः पाककर्तृरूपः अर्थः बुद्धमेतत्। तर्हि उत्तरसूत्रे कृदन्ते अपि तथैव अस्ति प्रकृतेः प्रत्यय प्रकृतिप्रत्यययोः स्वतन्त्रः कश्चन अर्थः नास्ति एवमेव तद्धितान्तेपि औपगवः अस्ति अणप्रत्ययस्य यद्यपि अणप्रत्यये शास्त्रीयम् अर्थवत्त्वं विद्यते तथापि लौकिके प्रयोगे प्रसिद्धत्वम् अर्थवत्त्वं नास्ति इति कृत्वा केवलस्य प्रत्ययस्य केवल प्रकृतेः पृथक् अर्थवत्त्वं नास्ति अतः एकार्थी भावरूपम् अर्थवत्त्वम् अर्थवत्त्वम् उत्तरसूत्रे वर्तते एवमेव समासेपि राजपुरुषसमासेपि विशिष्टशक्त्या कश्चन अर्थः बोध्यते इति प्राचीनानां मतं। द्वितीयः तावत् पूर्वपक्षः उत्तरसूत्रे कीदृशम् अर्थवत्त्वम् एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्वम् अर्थवत्त्वम्। इदानीम् एतत् मतं यदस्ति तन्मतं समीक्षति यः पूर्वपक्ष आगतः कि एतत् प्राचीनैः यद् पूर्वपक्षी पुनः वदति प्राचीनैः यत् द्विविधात्मकम् अर्थवत्त्वं स्वीकृतं तत् सम्यक् नास्ति। कथं सम्यक् नास्ति? यतो हि पूर्वसूत्रे पृथक् अर्थवत्त्वं स्वीक्रियते उत्तरसूत्रे च पृथक् अर्थवत्त्वं स्वीक्रियते इति कृत्वा द्विविधात्मकं द्विविधम् अर्थवत्त्वम् आगच्छति। द्विविधम् अर्थवत्त्वं चेत् पूर्वसूत्रे अर्थवत् शब्द अर्थवत् पदस्य अर्थवत् शब्दस्य तावत् पृथक् अर्थः उत्तरसूत्रे अर्थवत् पदस्य पृथक् अर्थः समानः अर्थः नास्ति। समानः अर्थः नास्ति तर्हि किं कर्तव्यं भवति? शब्दे काचित् शक्ति भवति तया शक्त्या अर्थस्य बोधो भवति तया शक्त्या अर्थबोधो जायते। पूर्वसूत्रे यद् अर्थवत् पदमस्ति तस्य अर्थवत् शब्दस्य अर्थवत् पदस्य कः अर्थः? वृत्तिमत्त्वरूपः अर्थः वृत्तिमान् अर्थः तथा अर्थः अस्ति पूर्वसूत्रे अर्थवत् शब्दस्य। तत् परित्यज्य इदानीम् अर्थवत् शब्दस्य उत्तरसूत्रे पृथक् तावत् अर्थः क्रियते एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्वम् अर्थवत्त्वम् इति एतत् स्वीक्रियते। तर्हि भिन्ना भिन्ना शक्ति तत्र शक्ति भिन्ना तत्र शक्ति अपि भिन्ना सम्बन्धः अपि भिन्ना पृथक् शक्तिकल्पनं भवति पृथक् शक्तिकल्पनं पृथक् सम्बन्धकल्पनम् अत्र उत्तरसूत्रे पृथक् शक्ति पृथक् सम्बन्धः इति कृत्वा नूतनः सम्बन्धः नूतना शक्ति नूतना नूतना शक्ति स्वीक्रियते इति कृत्वा महत् गौरवं स्यात्। इति मतं प्राचीनानां मतमस्ति प्राचीनानां मतं मते गौरवमस्ति। तद् गौरवं कथं? पुनः पूर्वपक्षी वदति नवीनं पक्षमादाय नवीनाः ये सन्ति ते वदन्ति ते अन्यदेव अर्थवत्त्वं स्वीकुर्वन्ति अतः ते दोषं यच्छन्ति कि अयि भो प्राचीनाः भवद्भिः यत् प्रतिपादितं यत् पूर्वसूत्रे पृथगर्थवत्त्वम् उत्तरसूत्रे पृथगर्थवत्त्वं तत्
वरम नास्ति यतो हि शब्दाधिकारा कर्तव्यो भवति शब्दाधिकारे गौरवं भवति यदि एकम उभयत्र एकम अर्थवत्त्वं स्यात् तर्हि लाघवम् एकत्र समानम एव अर्थवत्त्वं यदि स्यात् उभयत्र समानम अर्थवत्त्वं स्यात् तर्हि लाघवम् अस्ति लाघवं किमस्ति अर्थाधिकारा कर्तव्यो भवति यादि सः अर्थः पूर्वसूत्रे अर्थवत् शब्दस्य तादि सः एव अर्थात् तदेव अर्थोत्पदम् आगच्छति यः अर्थः अर्थवत् शब्दस्य पूर्वसूत्रे अस्ति सः एव अर्थः यदि स्वीक्रियते तदानीम् अर्थाधिकारः अर्थाधिकारः अर्थात् शब्दस्य यः अर्थः सः अर्थः एव उभयत्र सर्वत्र तदानीम् अर्थाधिकारः शब्दाधिकारः शब्दमात्रम् आगच्छति तस्य शब्दस्य पृथक् अर्थः पृथक् अर्थश्चेत् पृथक् नूतना शक्ति तदर्थ बोधिका नूतना शक्ति तावत् कल्पयितव्या भवति तथा च नूतनः कश्चन सम्बन्धः कल्पितो भवति इति कृत्वा गौरवं जायते अतः गौरवात् प्राचीनानां मतं सम्यक् नास्ति इति नवीना आक्षिपन्ति नवीना वदन्ति अतः अस्माभिः किं कर्तव्यं तदानीं नवीना वदन्ति उभय सूत्र साधारणम् अर्थवत्त्वं यदि स्वीक्रियते तर्हि लाघवम् अस्ति उभय सूत्र साधारण अर्थवत्त्वं किमस्ति उभय सूत्र साधारणम् अर्थवत्त्वम् एतत् संज्ञा फलभूत विभक्ति कर समभिप्याहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्त्वं वदन्तु एक पारत्रयं भवन्तः एतत् संज्ञा फलभूत विभक्ति इतर समभिव्याहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्त्वम् वदतु एत पञ्चवारं तर्हि इदम् उभयसूत्रसाधारणम् अर्थवत्त्वं वर्तते उभयसूत्रसाधारणम् अर्थवत्त्वम् एतत् संज्ञा फलभूतविभक्तितर समभिव्याहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्त्वं यथा भवन्तः पश्यन्तु रामः इत्यत्र राम इति अर्थवत् अस्ति राम इति अर्थमान अस्ति न अत्र राम इत्यत्र अर्थवत्त्वं तावत् माने इदं जल्लक्षणमस्ति नवीनानां जल्लक्षणमस्ति तल्लक्षणं सङ्घटनीयं नवीनानां किं लक्षणम् एतत् संज्ञा यथा एतत् संज्ञा इत्यत्र समासद्वयं सम्भवति एषा चासौ संज्ञा एतत् संज्ञा कर्मधारे समासः तथा च एतस्य संज्ञा इति एतत् संज्ञा षष्ठी तत्पुरुष समासः अत्र कर्मधारे समासः सम्भवति तथापि स्वीक्रियते षष्ठी तत्पुरुष समासः एव स्वीक्रियते कथम् अग्रे आगमिष्यति अत्र एतत् संज्ञा इत्यत्र कः समासः षष्ठी तत्पुरुष समासः कर्मधारे समासः नास्ति कर्मधारे षष्ठी तत्पुरुषयोर्मध्ये भेदः किमस्ति कर्मधारे षष्ठी यदा एषा चासौ संज्ञा इति स्वीक्रियते तदानीम् एषा एतत् पदेन प्रातिपदिकसंज्ञा क्रियते एषा एतत् संज्ञा इत्यनेन अपि प्रातिपदिकसंज्ञा एषा एतत् संज्ञा प्रातिपदिकसंज्ञा यदा षष्ठी तत्पुरुष समासः तदानीम् एतस्य संज्ञा एतस्य अर्थात् चिकित्सितस्य यस्य प्रातिपदिकसंज्ञा इष्टा तत् एतत् पदेन ग्राह्यं यथा राम इत्यस्य प्रातिपदिकसंज्ञा चिकित्सिता अस्ति अतः राम इति एतत् पदग्राह्यं तर्हि एतस्य संज्ञा अर्थात् राम इत्यस्य चिकित्सित राम इत्यस्य प्रातिपदिकसंज्ञा बुद्धम् उभयोर्मध्ये भेदः अवगतः यदा कर्मधारः समासः तदानीं प्रातिपदिकसंज्ञा गृह्यते एतत् पदेन प्रातिपदिक संज्ञापदेन संज्ञा प्रातिपदिकसंज्ञा एषा चासौ संज्ञा प्रातिपदिकसंज्ञा षष्ठी तत्पुरुषसमासः यदि स्वीक्रियते तर्हि एतस्य एतत् पदेन राम इति गृह्यते राम इत्यस्य चिकित्सिता प्रातिपदिकसंज्ञा
राम इति जस्य प्रातिपदिक संज्ञा चिकित्सिता अस्ति एतत् पदेन तद्ग्राह्यं षष्ठी तत्पुरुष समासः यदि स्वीक्रियते। अतः अत्र षष्ठी तत्पुरुष समासः वर्तते सिद्धान्तत्वेन। अतः तर्हि पुनः प्रश्नः कर्तव्यः। अत्र पूर्वपक्षी पुनः वदति एतत् संज्ञा फलभूत इत्यत्र एतत् संज्ञा इत्यत्र कः समासः। तदानीम् उत्तरपक्षी वदति यत् एतत् संज्ञा इत्यत्र षष्ठी तत्पुरुष समासः, अत्र कर्मधारे समासः नास्ति। एतत् पदेन यस्य प्रातिपदिक संज्ञा चिकित्सिता एतत् पदेन तद्ग्राह्यं बुद्धम् एतत् यथा कस्य प्रातिपदिक संज्ञा चिकित्सिता राम इत्यस्य। अतः एतत् पदेन कः ग्राह्यः? राम इति ग्राह्यः। तर्हि एतस्य राम इत्यस्य चिकित्सिता संज्ञा क्या का अस्ति? प्रातिपदिक संज्ञा अस्ति। एतत् संज्ञा प्रातिपदिक संज्ञा फलभूत व्यक्ति का अस्ति? शुभ व्यक्ति अथवा शुभ व्यक्ति शुभ व्यक्ति। एतत् संज्ञा फलभूत विभक्ति शुभ व्यक्ति। एतत् संज्ञा फलभूत विभक्ति इतर एकविंशति शुभ प्रत्यया सन्ति तान् प्रत्ययान् परित्यज्य संपूर्णं जगत् तदितर भविष्यति। एतत् संज्ञा फलभूत विभक्तितर घटपटादि। अतः घटपटादि उच्यते आदिपदेन सर्वं जगत् ग्राह्यम्। एकविंशति प्रत्ययान् अतिरिच्य एकविंशति प्रत्ययान् परित्यज्य संपूर्णं जगत् स्वीकर्तुं शक्यते। घटपट मठ भवन इत्यादिकं एमाई इत्यादिकं सर्वं स्वीकर्तुं शक्यते। तर्हि घटपटादि उच्यते। तर्हि एतस्य अर्थात् राम इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा का संज्ञा? प्रातिपदिक संज्ञा। तत्फलभूता विभक्ति आदमी स्वाद व्यक्ति यथा शुभ व्यक्ति आगमनी स्वाद व्यक्ति। एतत् संज्ञा राम इत्यस्य चिकित्सिता एतस्य संज्ञा राम इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा। तत्फलभूता विभक्ति आगमनी एवं वक्तव्यम् आगमनी स्वाद विभक्ति तदितर घटपटादि एकविंशति प्रत्यान अतिरिच्य संपूर्ण घटपटादि संपूर्ण जगत् स्वीकर्तुं शक्यते। बुद्धम् एतत् संज्ञा फलभूत विभक्तितर घटपटादि समभिव्याहारः नाम नियत पूर्वापरिभावः। समभिव्याहारः अर्थात् नियत पूर्वापरिभावः समभिव्याहार पदस्य अर्थः। समभिव्याहार तो नियत पूर्वापरिभाव माने अयम पूर्वम पूर्वः स्यात् अयम परः स्यात् इति नियमः यत्र भवति तादृशः पूर्वापरिभाव रूपः यः नियमः सः समभिव्याहार उच्यते। समभिव्याहारो नाम नियत पूर्वापरिभावः। तर्हि नियत पूर्वापरिभावः यथा रामः इत्यत्र राम प्रकृतिः पूर्वमेव भवति प्रत्ययः पर एव भवति। अतः नियत पूर्वापरिभावः प्रत्यययोः तावत् नियत पूर्वापरिभावः विद्यते अतः समभिव्याहारः। तर्हि घटपटादेः समभिव्याहारः राम इत्यस्य राम इति पदं तदानीम् अर्थबोधको भविष्यति यदा घटपटादेः समभिव्याहारः स्यात्। पूर्वः स्यात् घटादेः घटादिः पूर्वः स्यात् अथवा परः स्यात् एतादृशनियमः अस्ति किं? नास्ति। केवलं विभक्ति एव अपेक्षा अस्ति। विभक्तेः विभक्तिः आगच्छति तर्हि अहं राम इति पदं स्वकीयम् अर्थं लोके बोधयिष्यति। विभक्ति एव आवश्यकता अस्ति। विभक्ति इतर घटपटादि आवश्यकता नास्ति। अतः विभक्तितर कः? घटपटादि। घटपटादि समभिव्याहारानपेक्षया लोके अर्थबोधजनकत्वं राम इत्यत्र आगतं न वा? बोधजनकः राम इति अस्ति। विभक्तितर घटपटादि समभिव्याहारा अपेक्षया राम इति पदम् अर्थ लोके अर्थबोधजनकमस्ति अथवा विभक्तितर समभिव्याहारापेक्षया विभक्तितर राम इति पदं विभक्तितर
समभिप्याहारापेक्षया विभक्ति इतर घटपटादि घटपटादि समभिप्याहारापेक्षया लोके अर्थबोधजनक अस्ति अथवा विभक्ति इतर घटपटादि समभिप्याहारानपेक्षया लोके अर्थबोधजनक अस्ति अनपेक्षया अपेक्षा नास्ति अनपेक्षा अर्थात घटपटादि आवश्यकता नास्ति विभक्ति विभक्ति इतरस्य घटपटादेः आवश्यकता नास्ति आवश्यकतां विना घटपटादेः संभिप्याहारानपेक्षैव लोके अर्थबोधजनकत्वं राम इत्यत्र वर्तते अर्थबोधजनकत्वं अर्थवत्त्वम् अतः अर्थवत्त्वम् आगतं राम इत्यत्र अर्थवत्त्वम् आगतं चेत् अर्थमान रामिति अतः तस्य प्राप्त अर्थवत्त्वम् आगच्छति तर्हि प्रातिपदिक संज्ञा बुद्धम् इदानीम् इदानीं संघटयितुं शक्यते लक्षणं कथं संघटयितव्यं वदतु एकवारम् एतस्य एतस्य संज्ञा राम इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तत्फलभूता विभक्ति आगमनी स्वाद विभक्ति तदितर तत्संभिप्याहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं राम इत्यत्र वर्तते अतः अर्थवत्त्वम् आगतम् अर्थवत्त्वात् प्रातिपदिक संज्ञा प्रातिपदिकत्वात् स्वादेव भवन्ति इति तावत् लक्षणम् इति लक्षणं संघटितं भवति लक्षणस्य तावत् संघटनम् अस्माभिः कृतं बुद्धम् एतत् संज्ञा तदेव तावद् उक्तम् इदानीम् अग्रे पठन्तु संभिप्यार नियत पूर्वा परिभाव अर्थात राम राम इति प्रकृति पूर्वम प्रत्यय इति पर भवति लोके पूर्वा परिभाव प्रकृति प्रत्ययो भवति प्रकृति प्रकृतेः प्रत्ययस्य च नियत पूर्वा परिभाव घटपटादेः पूर्वापरिभावः रूपणि कश्चन नियमः नास्ति प्रत्ययः परः इति नियमः अस्ति प्रकृतिः पूर्वम् इति अस्ति नै तर्हि नियतपूर्वापरिभावः अस्ति प्रकृतिप्रत्ययोर्मध्ये घटपटादिमध्ये तावत् नियतपूर्वापरिभावः नास्ति असंविव्यहार घटपटादि अपेक्षा अपि नास्ति राम इति स्वकीयम् अर्थं यदा बोधयति राम इति पदं स्वस्य अर्थं घटपटादि संभिव्यहारम् अनपेक्षैव घटपटादि घटपटादि शब्दम् अनपेक्षैव राम इति स्वकीयम् अर्थं बोधयति राम इति पदं स्वकीयम् अर्थं बोधयति अतः तस्य संभिव्यहारस्य घटपटादि संभिव्यहारस्य आवश्यकता नास्ति विभक्ति इतर केवल विभक्ति अपेक्षा अस्ति बुद्धं विभक्ति इतरस्य घटपटादि अपेक्षा नास्ति अतः राम इत्यत्र अर्थवत्त्वम् आगतम् बुद्धं संघटितम् अग्रे न एतत् संज्ञा फलभूत विभक्ति प्राप्तम् एतस्य राम इत्यस्य चिकित्सा प्रातिपदिक संज्ञा अन्वय वदतु ततः एव आरभ्यताम् ततः एव वक्तव्यम् एतत् न चलति आदिगौरवेण कटाक्षयन् उभयसूत्र साधारणान्तराः एतत् संज्ञायते एतत् संज्ञाः इतः तावत् एतत् संज्ञा एतस्य रामित्यस्य यस्य अर्थवत्त्वं चिकीर्षितं तदेतत् पदेन या संज्ञा प्राकृतिकादि संज्ञा तत्फलभूता विभक्तिः उत्पस्यमाना स्वादिविभक्तिः तदितरः घटादि तत्समभिव्याहार अनपेक्षया एव लोके रामेत्यादितः दशरथापत्याद्यर्थविषयकबोधस्य जननात् अर्थवत्त्वं
विवक्षितमिति नोक्तदोषः इति वाच्यम्। हाँ बुद्धम् इति वाच्यम् इति लक्षणम् इदानीम् अस्माकम् इदानीम् लक्षणम् निष्पन्नम् यत् एतत् संज्ञा फलभूत विभक्ति इतर संविभ्य रामितस्य कृषिता प्रातिपदिक संज्ञा तत्फलभूता विभक्ति उत्पत्स्यमाना अत्र उत्पत्स्यमाना इति अस्ति तदेव भवन्तः कुर्वन्तु। उत्पत्स्यमाना स्वाद विभक्ति तदितर घटपटादि घटपटादि संविव्यारा अनपेक्षैव लोके अर्थबोधजनकत्वं रामा रामपदस्य वर्तते अतः राम इत्यत्र अर्थवत्वम् आगतम् अतः तस्य प्रातिपदिक संज्ञा प्रातिपदिकत्वात् स्वादयः भवन्ति लक्षणं लक्षणं संघटितम्। हाँ कन्दुकन्ताद् चञ्चा शब्दात् सुपि किमुक्तम् इदानीं तर्हि पूर्वपक्षी पुनः वदति इदानीम् अपरः पूर्वपक्षः आगतः पर प्रथमः पूर्वपक्षः प्राचीनानां मतं सम्यक् नास्ति ततः नवीनानां मतम् आगतं नवीनानां यत् मतम् आगतं नवीनानाम् एतत् संज्ञा तत् लक्षणं सङ्घट्यताम् तर्हि लक्षणं जो उत्तरपक्षी भविष्यति त एवम् राम इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तत्फलभूता विभक्ति आगमनी स्व एवं लक्षण तावत् सङ्घटनीयं भवति उत्तरपक्षिणा। पुनः पूर्वपक्षी वदति कि अयि भो एतल्लक्षणस्वीकारेऽपि दोषः भवता भवत् लक्षणस्वीकारेऽपि दोषः तर्हि कः दोषः तदानीम् उच्यते कि राम इति यदस्ति राम इति इत्यत्र अर्थवत्वमेव न भविष्यति कथम् अर्थवत्वं न यतो लोके तावत् न केवला प्रकृतिः प्रयोक्तव्या नापि केवलः प्रत्ययः केवलस्य केवलस्या प्रकृतेः प्रयोगः न कर्तव्यः तर्हि राम लोके तु प्रकृतिप्रत्यययोः उभयोः प्रयोगः भवति अतः ताव अतः राम इत्यत्र अर्थवत्वं न सम्भवति कथं न सम्भवति यतो हि सुप्रत्यय एतत् संज्ञा राम इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तर्हि प्रकृते प्रत्ययस्य अपेक्ष प्रत्ययम् अपेक्ष्य लोके अर्थबोधजनकत्वं राम इत्यस्य अस्ति ततः प्राक् प्रत्ययं विना यावत् प्रत्ययः नागच्छति यावत् स्वादिप्रत्ययः नागच्छन्ति तावत् राम इत्यत्र अर्थवत्वं नास्ति राम इत्यस्य इत्यत्र अर्थवत्वं कदा यदा स्वादिप्रत्ययः भविष्यन्ति तदानीं तर्हि इदानीम् अर्थवत्त्वमेव नाम अर्थवत्त्वं नास्ति अर्थवत्त्वाभावात् प्रातिपदिक संज्ञा न भविष्यति इति पुनः पूर्वपक्षी वदति कि राम इत्यत्रैव इत्यस्य एतद् लक्षणस्वीकारेऽपि राम इत्यस्य अर्थवत्त्वं भवितुं न शक्यते कथं भवितुं न शक्यते यतोहि केवलस्य राम इति प्रकृतेः तावत् अर्थवत्त्वं नास्ति यावत् प्रत्ययः नागच्छति परः प्रत्ययो नागच्छति तदानीम् अर्थवत्त्वं राम इत्यस्य नास्ति अर्थवत्त्वाभावात् प्रातिपदिक संज्ञा एव न स्यात् तदानीम् उच्यते कि एवं नास्ति वस्तुतः तर्हि उत्तरपक्षी पुनः वदति कि सम्भावितः यः अर्थ लोके प्रत्ययम् आश्रित्य सम्भावितं यद् अर्थवत्त्वं तद् अर्थवत्त्वम् आदाय प्रातिपदिक संज्ञा कर्तव्या अतः सम्भावितम् अर्थवत्त्वम् आदाय अस्माभिः सम्भावितमस्ति अग्रे स्वादिविभक्तिम् आश्रित्य अर्थवत्त्वम् अस्य वर्तते तद् अर्थवत्त्वम् अत्र आरोप्य तदा प्रातिपदिक संज्ञा कर्तव्या इदानीं लक्षणस्य अनुपत्ति नास्ति उत्तम सर्वैः सम्भावितम् अर्थवत्त्वम् आदाय प्रातिपदिक संज्ञा कर्तव्या इति कृत्वा न लक्षणानुपत्तिः इति तात्पर्यमस्ति पूर्वपक्षः अवगतः पूर्वपक्षः कः कि इदानीं यद् अर्थवत्त्वं राम इत्यस्य उच्यते भवद्भिः यत् प्रतिपादितं तद् राम इत्यस्य अर्थवत्त्वमेव नास्ति कथम् अर्थवत्त्वं नास्ति यतोहि यदा यावत् स्वादिप्रत्ययः न भवन्ति तदानीं यदा प्रत्ययः परो न भवति तदानीं लोके प्रयोगार्हता एव न भवति तर्हि अर्थवत्त्वं नास्ति अर्थवत्त्वाभावत् प्रातिसंज्ञा
राम इत्यत्र अर्थवत्त्वं राम इत्यत्र अर्थवत्त्वं नास्ति तदानीम् उच्यते संभाव राम इत्यत्र संभावितं जदत्वत्त्वं तदर्थवत्त्वम् आदाय प्राक्तिक संज्ञा अस्माभि कर्तव्या हम अतः न लक्षणानुपत्ति संभावितं तत्र तत्र संभावितम् अस्ति स्वाद व्यक्ति अतएव स्वाद व्यक्ति इतर इत्युक्तम् आम् स्वाद व्यक्ति तु संभिप्यार आवश्यक अस्ति एव आम् न लक्षणानुपत्ति इति उत्तर पक्षी वदति अग्रे भविष्यति कि मत्वा अग्रे यदा भविष्यति अग्रे माने स्वादि प्रत्यय सति यह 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 अर्थ यद अर्थवत्त्वम् आगमिष्यति तद अर्थवत्त्वम् आदाय प्रातिपदिक संज्ञा कर्तव्या अतः लक्षणानुपत्ति नास्ति इति भावः बुद्धमेतत् बुद्धम् हा किमपि प्रष्टुमिच्छति अपेक्षा तु संभावितम् अर्थवत्त्वम् अर्थ अग्रे अग्रे यद अर्थवत्त्वम् विभक्ति संविप्यारे यद अर्थवत्त्वम् तत् संभावितम् अर्थवत्त्वम् आदाय प्रातिपदिक संज्ञा कर्तव्या इति तात्पर्यम् अस्ति नागेशस्य इदं तात्पर्यमस्ति पुनः पूर्वपक्षी वदति कि अयि भो भवद्भिः यत् लक्षणं प्रत्तं यत् लक्षणं प्रतिपादितं तत् तेन लक्षणेन प्रत्ययपरुदासः विफलः भवति प्रत्ययपरुदासः तावत् प्रत्ययपरुदासस्य विफलता जायते कथम् इति चेत् तर्हि एतत् यथा हर्षु इत्यत्र एतत् प्रत्ययपरुदासः कथं कृतः अस्ति अप्रत्यय इति किं प्रत्ययपरुदासस्य किं प्रयोजनं हर्षु इत्यत्र करोसि इत्यत्र सुप् सिपोः प्रातिपदिक संज्ञा मा भूत् इति एतदर्थम् प्रत्ययपरुदासः कृतः अस्ति प्रत्ययपरुदासः कथं कृतमस्ति हर्षु करोसि इत्यत्र सुप्सिपो मा भूत् प्रातिपदिक संज्ञा मा भूत् इदानीम् एतल्लक्षणस्वीकारे एतल्लक्षण उत्तरपक्षी पूर्वपक्षी किं वदति कि इदानीं प्रत्ययपरुदासः विफलः स्यात् यदि एतादृशम् अर्थवत्त्वं भवद्भिः स्वीकृतं स्यात् तर्हि प्रत्ययपरुदासः विफलः स्यात् अप्रत्यय इति परुदासः किमर्थः कृतः हर्षु करोसि इत्यत्र सुप्सिपोः प्रातिपदिक संज्ञा मा भूत् इति एतदर्थं प्रत्ययपरुदासः कृतोऽस्ति इदानीम् एतत् संज्ञा सु इत्यस्य हर्षु करोसि हरिषु इति एतद् घटक सुप इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तत्फलभूता विभक्ति आगमनि स्वाद्विभक्ति तदितर हरि तदितर हरि हरिसम्भिप्याहारानपेक्षया लोके अर्थबोधजनकत्वं सु इत्यस्य अस्ति अथवा हरि इत्यस्य सम्भिप्याहारापेक्षया लोके अर्थबोधजनकत्वम् अस्ति सम्भिप्याहारापेक्षया मतलब हरिपदं न भविष्यति तर्हि लोके अर्थवत्त्वं शास्त्रीयम् अर्थवत्त्वं सुप् इत्यस्य भवितुमर्हति किन्तु लौकिकम् अर्थवत्त्वं प्रकृतिं विना नागमिष्यति अतः प्रकृतेः सम्भिप्याहारापेक्षैव लोके अर्थबोधजनकत्वं स्व वर्तते इति कृत्वा तावत् यद् अर्थवत्त्वं तद् अर्थवत्त्वं सुप् इत्यत्र अस्ति नास्ति अस्ति नास्ति कथं नास्ति यतोहि एतत् संज्ञा सुप् इत्यस्य चिकित्सिता हर्षु इति एतद् घटक सुप् इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तत् फलभूता व्यक्ति उत्पत्स्यमाना स्वाद् व्यक्ति तदितर हरि तदितर हरि हरिषु इत्यत्र हरि हरि इति संविप्याहार अपेक्षैव लोके अर्थबोधजनकत्वम् अस्ति अतः संविप्याहार अनपेक्षया लोके अर्थबोधजनकत्वं नास्ति अतः अर्थवत्त्वाभावात् अर्थवत्त्वमेव नास्ति अर्थवत्त्वाभावात् प्रातिपदिक संज्ञा न भविष्यति अर्थवत्त्वाभावात् एव प्रातिपदिक संज्ञाया प्राप्तिर्नास्ति तदर्थं प्रत्ययपरुदासो न कर्तव्यो भवति प्रत्ययपरुदासः न कर्तव्यः इति कृत्वा प्रत्ययपरुदासः विफलः भवति भवतां मते ये तावत् नवीनाः सन्ति पूर्वपक्षी वदति भवतां पक्षे प्रत्ययपरुदासः विफलः भवति अर्थवत्त्वादेव प्रातिपदिक संज्ञा न भवति प्रातिपदिक संज्ञाया प्राप्तिरेव नास्ति प्राप्तौ सत्यान् निषेधः इति नियमात् यदा प्राप्ति तदानीं तावत् निषेधः कर्तव्यः अतः प्रत्ययपरुदासः विफलः स्यात् इति पूर्वपक्षः तदानीम् उत्तरपक्षी वदति
इदानीम् उत्तरपक्षं शृण्वन्तु कि अयि भो इति कृत्वा अस्माकं नवीनानां मते महत् लाघवं भवद्भिः यद् उच्यते यत् प्रत्ययपुरुदास विप्लव भवति सूत्रे एकमेव तावत् अप्रत्ययपदं दत्तमस्ति तर्हि एकमेव अपरत्यय तद् तत् तावत् अप्रत्ययपदं प्रत्ययान्तपरुदासार्थं विद्यते प्रत्ययपरुदासार्थं नास्ति अतः प्रत्ययपरि अस्माकं जल्लक्षणमस्ति अस्माभिः नवीनैः जल्लक्षणं स्वीक्रियते तत् लक्षण तल्लक्षण स्वीकारे प्रत्ययपरुदासो कर्तव्यो न भवति इत्यपि अस्माकं पक्षे लाघवम् अस्ति अतः एतदपि लाघवम् इति कृत्वा महत् लाघवम् अस्ति अतः आवृत्ति अपि न कर्तव्या भवति इति कृत्वा महत् लाघवम् अतः अस्माकं मते प्रत्ययपरुदास विफल एव विद्यते अतस्य आवश्यकता एव नास्ति अतः एत अस्माकं मते लाघवं वर्तते अस्मात् कारणादेव अस्माभिः नवीनैः एतादृशसमर्थत्वं स्वीक्रियते पूर्वमपि पूर्वं भवतां पक्षे दोषः इदानीमपि अस्माकं पक्षे एतत् प्रत्ययपरुदासो न कर्तव्यो भवति इदमपि लाघवम् अस्ति अतः एतत् लाघवम् आदाय तावत् एतादृशम् उभयसूत्रसाधारणम् अर्थवत्त्वम् अवश्यं स्वीकर्तव्यं बुद्धम् उत्तरपक्ष न बुद्ध प्रत्ययपरुदास विफलेव सुप सुप एतत् संज्ञा सुप हरसु इति एतत् घटक सुप इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तत्फलभूता विभक्ति उत्पत्स्यमाना स्वाद्विभक्ति तदितर हरि हर संविप्य आरापेक्षया लोके अर्थबोधजनकत्वम् अस्ति सुप इत्यस्य अथवा संविप्य आरा अनपेक्षया लोके अर्थबोधजनकत्वम् अस्ति अपेक्षया अनपेक्षया तर्हि अनपेक्षया नास्ति अतः अर्थवत्त्वं नास्ति अर्थवत्त्वं नास्ति सुप इत्यस्य अतः प्रातिपदिक संज्ञा अर्थवत्त्वाभावादेव प्रातिपदिक संज्ञा न भविष्यति अतः प्रत्ययपरुदासः अस्माकं मते विफल एव पूर्वपक्षी यद् वदति प्रत्ययपरुदासः तावत् विफलः तर्हि इदम् अस्माकं मते लाघवम् अस्ति उत्तरपक्षी विफलश्चेत् विफलः यतो हि भगवता पाणिनिना एकमेव अपरत्ययपदं दत्तमस्ति अस्माकं नवीनानां मते अपरत्ययपदस्य आवृत्तिः कर्तव्या न भवति इति कृत्वा महत् लाघवम् एतदपि लाघवम् अर्थाधिकारः कर्तव्यो भवति शब्दाधिकारः न कर्तव्यो भवति इत्यपि लाघवम् अतः एतादृशम् उभयसूत्रसाधारणम् अर्थवत्त्वम् अवश्यम् अस्माभिः अङ्गीकृतं बुद्धम् उभयसूत्रसाधारणम् अर्थवत्त्वम् अस्माभिः अङ्गीकर्तव्यम् अग्रे अस्माकं मते लाघवम् अस्ति मम एव अयमेव आशयः अस्मात् कारणादेव उभयसूत्रसाधारणम् अर्थवत्त्वम् अस्माभिः स्वीकृतमस्ति कुत्र पठति भो भवान् अन्यत्र पठति अयम् अन्यत्र पठति अग्रे अग्रे हा किमस्ति मध्ये निरुक्तार्थवत्र विरहेण हा अग्रे निरुक्तार्थवत्त्वम् अर्थात् विरह अर्थात् अभावात् मने यद् अर्थवत्त्वम् उक्तम् अस्माभिः तद् अर्थवत्त्वस्य विरह अभावः अस्ति निरुक्तमने उक्तः अर्थः यद् उक्तः उक्तं यद् अर्थवत्त्वम् अस्ति तद् विरहेणैव तद् तदभावादेव बुद्धमेतत् ए उज्ज्वल मने यद् अर्थवत्त्वम् इदानीम् अस्माभिः प्रतिपादितं तद् विरहादेव तद् अभावादेव तावत् प्रत्ययस्य प्रातिपदिक स तदभावादेव अर्थवत्त्वाभावादेव प्रातिपदिक संज्ञा या प्राप्तिर्नास्ति अतः तदर्थं प्रत्ययपरिदासः न कर्तव्यः अर्थवत्त्वा
प्रत्यय प्रत्यय प्रदास कथम कृत अर्थवत्व सैत् प्रत्यय अर्थवत्व सैत् प्रत्यय अर्थवत्व सैत् तदानीम अर्थवत्वात् प्रातिपदिक संज्ञा यह प्राप्ति सैत् प्राप्ति सैत् तदानीम प्रत्यय प्रदासस्य आवश्यकता भवति बुद्धम इदानीम अर्थवत्वम एव नागच्छति कथम अर्थवत्वं नागच्छति हरिति संविप्याहारापेक्षैव लोके अर्थ विषयक भोजनकत्वं समविप्याहारा अनपेक्षया लोके अर्थ विषयक भोजनकत्वं नास्ति यावन्तः प्रत्यया सन्ति तेषां समेषां प्रत्ययानां स्वप्रकृत्य स्वप्रकृत्यपेक्षैव ते लोके अर्थ अर्थबोधजनका भवन्ति अतः तदितरपदेन प्रकृति ग्राह्या अतः अर्थवत्वमेव नास्ति अर्थवत्वाभिधः अर्थवत्व विधात् अर्थवत्वाभावादेव यद् अर्थवत्वम् अस्माभिः प्रतिपादितं निरुक्त अर्थवत्वम् अर्थात् एतत् संज्ञा फलभूत व्यक्ति इतरसं विप्यारा नपेक्षया लोके अर्थ विषयक भोजनकत्वम् इति निरुक्त अर्थवत्वाभावादेव प्रत्ययस्य प्रातिपदी संज्ञा संज्ञाया प्राप्तिरेव नास्ति अतः तदर्थं प्रत्ययप्रदासः आवश्यकः नास्ति इति नागेशः आशयः बुद्धम् आवश्यक आम आम प्रत्यान्तपरिदास तदर्थम एकमेव आवृत्ति न कर्तव्या इति तात्पर्यम् इदमस्ति नागेशस्य यत् अस्माकं मते आवृत्ति अपि न कर्तव्या भवति इति कृत्वा लाघवं मत लाघवं यदि त्यज्यते चेत् तर्हि मम अवगति न भविष्यति न त्यक्तव्यं किञ्चित् एक एव पठेत् हा भवान् एव पठेत् या अथवा अयं पठेत् अथवा उज्ज्वल कश्चन एकः पठेत् क पठति अनपेक्षया लोके अर्थविषयकबोधजनकत्वम् इत्येतावन्मात्र उक्तौ राज्यपुरुषः इत्येतद्घटके भूत राज्यपुरुष राज्ञः पुरुषः इति समुदायस्य पुरुषोत्तरसुविभक्तेतरघटपटादि समभिव्याहार अनपेक्षया अर्थबोधजनकत्वात् अर्थवत्त्वापत्तिः अतः एतत् संज्ञाफलभूतो विभक्तिविशेषणम् उपपादितम् इदानीं पूर्वपक्षी पुनः पूर्वपक्षः आगतः पूर्वपक्षी पुनः वदति पूर्वपक्षी वदति एतत् संज्ञाफलभूत इति किमर्थं दीयते अयि भो एतत् संज्ञाफलभूत पूर्वपक्षी वदति एतत् संज्ञाफलभूत इति विशेषणम् इति इत्यस्य का आवश्यकता एतदेव स्यात् विभक्ति इतरसं विव्याहारानपेक्षैव लोके अर्थविषयक भोजनकत्वम् अर्थवत्त्वम् एतादृशमेव अर्थवत्त्वं तावत् स्वीकर्तव्यम् एतत् संज्ञाफलभूत इत्यस्य आवश्यकता नास्ति विभक्ति इतरसं विव्याहारा इताराम् इत्यत्र विभक्ति विभक्ति इतरसं विव्याहारा घटपटादिसं विव्याहारानपेक्षया लोके अर्थविषयक भोजनकत्वं राम इत्यस्य वर्तते अतः राम इत्यत्र अर्थवत्त्वं समागतम् अतः प्रातिपदिक संज्ञा भविष्यति एतत् संज्ञाफलभूत इति अस्य आवश्यकता नास्ति तदानीम् उच्यते अयि भो यदि पूर्व उत्तरपक्षी वदति कि एतत् फलभूत इति आवश्यकता अस्ति अयि भो भवद्भिः तावत् सम्यक् नोच्यते भवद्भिः सम्यक् नोच्यते एतत् संज्ञाफलभूत इति न दीयते तर्हि राज्ञः पुरुषः इत्यत्र राज्ञः पुरुषः इति इत्यस्य प्रातिपदिक संज्ञा स्यात् राज्ञः पुरुषः इत्यत्र राज्ञः राजनङ्गस पुरुष इत्यस्य राजनङ्गस पुरुषसु इति एतद् घटकीभूत यः राजनङ्गस पुरुष इति अस्ति तस्य प्रातिपदिक संज्ञा स्यात् अतः एतत् संज्ञाफलभूत इति एतत् आवश्यकम् इति वदति उत्तरपक्षी प्रश्नः कथम् अस्ति तर्हि तत् सङ्घटयत तर्हि इदानीं पश्यन्तु एतत् संज्ञा राजनङ्गस पुरुष इत्यस्य चिकित्सिता एतत् संज्ञा इदानीं न दत्ता इदानीं किमस्ति विभक्तितरसंविप्यारापेक्षा तर्हि विभक्तितर विभक्ति सुव्यक्ति राजनङ्गस पुरुष सुव्यक्ति सुव्यक्तितर घटपटादि संविप्याहारानपेक्षया
लोके अर्थ विषय गोजलकत्व अस्ति न वा राजन नस पुरुष इत्यस्य अरे राजन नस पुरुष इत्यस्य सुव्यक्तितर सुव्यक्ति हो तो आवश्यकता अस्ति को सुव्यक्ति घटपटादि थोड़ी आवश्यकता नास्ति सुव्यक्ति रे हो तो आवश्यकता अस्ति राजन नस पुरुष इति ए इति एतत् तदा यदा सु आगमिष्यति तदा स्वदिक स्वकीयमर्थं बोधयति लोके अतः सुव्यक्तितर इदानीम् अस्माकं लक्षणं किं निष्पन्नम् इदानीम् अस्माकं लक्षणं निष्पन्नम् विभक्तितर संविप्या आरानपेक्षया अर्थवत्त्वम् इति लक्षणं निष्पन्नम् एतादृश लक्षण स्वीकारे राजनङ्गस पुरुष इत्यस्य प्रातिपदिक संज्ञा स्यात् यतो हि विभक्ति सुव्यक्ति सुव्यक्तितर घटपटादि घटपटादि संविप्य आरा अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं राजनङ्गस पुरुष इत्यस्य अस्ति न वा अस्ति अर्थवत्त्वात् प्रातिपदिक संज्ञा स्यात् प्रातिपदिक संज्ञायां को दोषः नस इत्यस्य सुपो धातु प्रातिपदिकयो इत्यनेन नस इत्यस्य लुक् स्यात् वैराग्य पुरुष इति न स्यात् बुद्धमेतत् बुद्धं न बुद्धम् इदानीम् उच्यते एतत् संज्ञा फलभूत इति विशेषणं किमर्थम् एतत् संज्ञा फलभूत इत्यस्य आवश्यकता न पूर्वपक्षी वदति एतत् संज्ञा फलभूत इत्यस्य आवश्यकता नास्ति कथम् आवश्यकता नास्ति यतो हि एतत् संज्ञा फलभूत इति विशेषणाभावे अस्माकं लक्षणं अर्थवत्त्वस्य लक्षणं भविष्यति किं लक्षणं भविष्यति विभक्तितर विभक्ति सुव्यक्ति राजन नस पुरुष पुरुषोत्तर सुव्यक्ति धर्तुं शक्यते विभक्तितर सुव्यक्ति तदितर घटपटादि घटपटादि संविप्य आरा अनपेक्षया लोके अर्थबोध जनकत्वं राजनंगस पुरुष इत्यस्य अस्ति न वा विभक्ति सुव्यक्तितर अरे केवलं सुव्यक्ति आवश्यकता अस्ति वो राजनंगस पुरुष इति यदा पुरुषोत्तर सु आगमिष्यति तैराग्य पुरुष इत्यनेन लोके अर्थबोधो जायते तद सुव्यक्तितर से अपेक्षा अस्ति राजनंगस पुरुष इत्यस्य नास्ति तद सुव्यक्तितर घटपटादि घटपटादि संविप्य आरानपेक्षया लोके अर्थ विषयक बोध जनकत्वं राजनंगस पुरुष इत्यस्य वर्तते अतः अर्थवत्त्वम् आगतम् अर्थवत्त्वम् आगमिष्यति तैः प्रातिपदिक संज्ञा प्रातिपदिक संज्ञा चेत् सुबोधात् प्रातिपदिकयो नस इत्यस्य लुक् स्यात् सुबोधात् सुक् लुक् स्यात् अतः एतत् संज्ञा फलभूत इति विशेषणम् अवश्यं दातव्यं बुद्धम् एतत् एतत् संज्ञा फलभूत एतत् संज्ञा फलभूत इति विशेषणम् अवश्यं दातव्यं यदा एतत् संज्ञा फलभूत इति विशेषणं दीयते उत्तरपक्षी वदति उत्तरपक्षी वदति पूर्वपक्षी का पूर्वपक्षिणा किम् उक्तं किं स्यात् तदानीं सङ्घटयत तत् कथं कथं भो इदानीं तु विभक्तितर संविप्यारा विभक्ति एव विभक्ति विभक्तितः एव आरम्भः कर्तव्यः विभक्ति पुरुषोत्तर सुव्यक्ति एवं वक्तव्यं विभक्तितर विभक्ति विभक्तितर तत्संविप्यारानपेक्षया लोके अर्थबोध अर्थबोधजनकत्वं राजनंगस पुरुष इत्यस्य अस्ति अथवा संविप्यारापेक्षया अस्ति अनपेक्षया अस्ति अनपेक्षया अस्ति चेत् अर्थवत्त्वमागतम् अर्थवत्त्वमागतं चेत् प्रातिपदिक संज्ञा प्रातिपदिक संज्ञायां को दोषः लुक् स्यात् बुद्धम् अतः एतत् संज्ञा फल उत्तरपक्षी वदति एतत् संज्ञा फलभूत व्यक्ति इति विशेषणम् अवश्यं प्रदातव्यं यदा एतत् संज्ञा फलभूत इति फलभूत इति विशेषणं दीयते तदानीं दोषः नास्ति कथं दोषः नास्ति इदानीं पश्यन्तु एतत् संज्ञा राज एतत् एतत् पदेन किं ग्राह्यं एतत् संज्ञा राजनङ्गस् पुरुष इत्येतत् ग्राह्यं राजनङ्गस् पुरुष इत्येतत् ग्राह्यम्
तत्पदन किं ग्राह्यम्? एतद् सू अरे जस प्रातिपदिक संज्ञा चिकित्सिता अरे एतत् संज्ञा एतत् पदेन किं ग्राह्यम्? पुरुषु राजन हस पुरुष तस्य प्रातिपदिक संज्ञा इदानीं अस्ति एतत् संज्ञा फलभूत एतत् संज्ञा फलभूत इति अपसार्य एतस्य प्रातिपदिक संज्ञा या दूसरं दत्तम् अस्ति तदानीम् उच्यते एतत् एतत् अर्थात् पुरुष इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तत्फलभूता व्यक्ति उत्पत्समाना साज व्यक्ति तदितर सु पुरुषोत्तर सु तदितर भविष्यत् न वा तदितर पदेन सु ग्रहीतुं शक्यते न वा न ग्रहीतुं शक्यते पश्यतु इदानीं भो पुरुष पदात् सु प्रत्ययः कृतः न अस्ति न पुरुष पदात् सुप्रत्ययः कृतः अस्ति राजनगस पुरुष इति यो हि समुदायः तस्य यदा प्रातिपदिक संज्ञा क्रियते तत् प्रातिपदिक संज्ञा यदा क्रियते बुद्धं तत् समुदायस्य प्रातिपदिक संज्ञाम् आश्रित्य अयमेव पुरुषोत्तर सु व्यक्ति आगमिष्यति अथवा अन्य व्यक्ति आगमिष्यति तदितर पदेन सु ग्रहीतुं शक्यते न वा अरे बुद्धम् एतत् पदेन किं गृह्यते एतत् पदेन राजनङ्गस पुरुष पुरुष इति गृह्यते एतस्य संज्ञा राजनङ्गस पुरुष इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तत्फलभूता समुदायस्य प्रातिपदिक संज्ञा तत्फलभूता व्यक्ति उत्पत्स्यमाना स्वाद व्यक्ति सु व्यक्ति पुरुषोत्तर सु व्यक्ति भविष्यति अथवा अन्य व्यक्ति भविष्यति समुदाय से प्रातिपदिक चिकित्सित प्रातिपदिक संज्ञा फलभूत व्यक्ति पुरुषोत्तर सु व्यक्ति अथवा अन्य व्यक्ति पुरुष अथवा सु व्यक्ति अन्य व्यक्ति ये तो पुरुष इति एतस्य चिकित्सिता प्रातिपदिक संज्ञा तत्फलभूता व्यक्ति आगमनी स्वाद व्यक्ति सु व्यक्ति एतदस्ति समुदायात् अयं सु प्रत्ययः नास्ति अतः तदितरपदेन एतत् ग्रहीतुं शक्यते तदितरपदेन एतत् ग्रहीतुं शक्यते न वा तदितरपदेन ग्रहीतुं शक्यते न वा एतत् संज्ञा राजन् इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तत्फलभूता व्यक्ति उत्पत्स्यमाना तदितर पुरुषोत्तर सु तत्सम्विप्यारा अनपेक्षया लोके अर्थ विषयक भोजनकत्वं राजनगस पुरुष इत्यस्य अस्ति अथवा संविप्यारा पेक्षया लोके अर्थ विषयक भोजनकत्वं अस्ति अरे सु न गमिष्यति तर्हि लोके अर्थ भोजनक भविष्यति सु अपेक्षया अनपेक्षया न राजनगस पुरुष इत्यस्य तदानीम् अर्थवत्वं भविष्यति यदा पुरुषोत्तर सु भविष्यति पुरुषोत्तर सु संविप्यारापेक्षैव लोके अर्थ विषयक भोजनकत्वं भविष्यति न केवल प्रकृति प्रयोक्तव्या नापि केवल प्रत्ययः पुरुषोत्तर सु प्रत्ययः न स्यात् तर्हि लोके अर्थ विषयक भोजनकत्वं राजनङ्गस पुरुष इत्यस्य न स्यात् अतः पुरुषोत्तर सु संविप्यारापेक्षैव लोके अर्थ विषयक भोजनकत्वम् अस्ति पुरुषोत्तर सु संविप्यारा अनपेक्षया नास्ति अतः तदितर संविप्यारा अनपेक्षया लोके अर्थबोधजनकत्वं नास्ति अतः अर्थवत्त्वाभावादेव प्रातिपदिक संज्ञा न भविष्यति अतः अर्थवत्त्वं नास्ति प्रातिपदिक संज्ञा न भविष्यति इदानीम् एतत् संज्ञा फलभूत इति विशेषणप्रदाने राजनङ्गस पुरुष इत्यस्य प्रातिपदिक संज्ञा इदानीं न भविष्यति अतः एतत् संज्ञा फलभूत इति एतत् आवश्यकं बुद्धं पूर्वपक्षिणा किं कः प्रश्नः कृतः मास्तु किं स्यात् एतदेव स्यात् एतत् संज्ञा फलभूत विशेषणं किमर्थम् एतत्
जापुर पक्षी भविष्य न तेन एतावत वक्तव्यम एतत् संज्ञा फलभूत इति विशेषण से अकावश्यकता यद विभक्ति तरसम विव्याहारान अपेक्षा लोके अर्थ विषय बोध जनकत्व अर्थवत्व यथा विभक्ति तर संविव्याहारान अपेक्षा लोके अर्थ विषय बोध जनकत्व राम इत्यस्य वर्तते अतः राम इत्यत्र अर्थवत्व प्राप्ति संज्ञा भविष्यति अतः एतत् संज्ञा फलभूत इत्यस्य आवश्यकता नास्ति एतावान् पूर्व पक्ष। फिर उत्तर पक्ष किम पक्षति कि अयि भो एवं नास्ति यदि एवं यथा व्यक्ति तर संविव्याहारान अपेक्षा लोके अर्थ विषय बोध जनकत्व अर्थवत्व यदि स्वीक्रियते तरी दोषः स्यात् का दोषः तरी राजन नस पुरुष इत्यस्य प्रातिपदिक संज्ञा अर्थवत्वात् अर्थवत्वं स्यात् अर्थवत्वात् प्रातिपदिक संज्ञाया आपत्ति स्यात् प्रातिपदिक संज्ञायां सत्यां सुबोधात् प्रातिपदिकयो इत्यनेन सुपोलुगापत्ति स्यात् तदानीं राज्ञः पुरुषः इति न स्यात् इति एतत् इष्टं रूपं न स्यात् अतः अस्माभिः एतत् संज्ञा फलभूत इति विशेषणम् अवश्यं प्रदातव्यं यदा एतत् संज्ञा फलभूत इति विशेषणं प्रदीयते तदानीं राजनगरस्पुरुष इत्यस्य प्रातिपदिक संज्ञा न भविष्यति यतोहि एतत् संज्ञा एतत् पदेन राजनगरस्पुरुष इति समुदायः गृह्यते एतस्य संज्ञा राजनगरस्पुरुष इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा तत्फलभूता व्यक्ति उत्पत्समाना स्वाद्व्यक्ति तदितर पुरुषोत्तर सु सु पुरुषोत्तर सु संविव्याहारा अनपेक्षया अनपेक्षालोके अर्थबोधजनकत्वं नास्ति अपितु पुरुषोत्तर सुसंविव्याहार अपेक्षैव लोके अर्थ बोध जनकत्व वर्तते अतः इति कृत्वा अर्थवत्वाभाव एतत् संज्ञा फलभूत विशेषण प्रदाने अर्थवत्वाभावादेव प्राक्पदिक संज्ञा न अर्थवत्व नास्ति प्राक्पदिक संज्ञा न भविष्यति सुपोलुगापत्तिर्दोषः नास्ति इति उत्तरपक्षिणा वक्तव्यं बुद्धमेतत् अग्रे चलामः आम् चलतु समाधानं दत्तं यदुच्यते उक्तं तदेव सर्वैः बुद्धं सर्वैः अवगतं हे भवत्यः न पठन्ति किं बुद्धौ आगच्छति बुध्यते हा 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 चलतु अग्रे तर्हि विडुधुक् दधे मधु इत्यादो विभक्त्यनपेक्षया विभक्त एव अर्थबोधजनकत्वात् अर्थवत्त्वं न स्यात् अतः अतोऽत्र एतत् संज्ञाफलभूतविभक्तिसमभिव्याहार अपेक्षया इत्येवम् अनुक्त्वा नञ् द्वयोपादानम् आदृतम् इदानीं पुरा पूर्वपक्षी वदति पूर्वपक्षिणा एवं वक्तव्यं कि इदानीम् अयि भो न एतत् संज्ञा फलभूत विभक्तितर इतर अव्यक्तितर संविव्याहारा अनपेक्षया विभक्तितर संविव्याहारा अनपेक्षया तन्नय द्वय इतर इतरोपि भिन्नः न शब्दस्य अर्थ भिन्न अनपेक्षया इतत्रापि न अस्ति इतरपदेनापि न अर्थः आगतः भिन्नः भिन्नरूपार्थः नर्थः भिन्नः तर्हि न द्वयोपादानं किमर्थम् अरे एतदेव साक्षात् वदतु पूर्वपक्षी वदति अयि भो कथम् एतत् एतत् संज्ञा न द्वयोपादानं किमर्थम् एतत् संज्ञा फलभूत विभक्ति समविव्याहारापेक्षया अरे प्रकृतेः प्रत्ययस्य अपेक्षा अस्ति प्रकृतिः प्रत्ययम् अपेक्षते अतः प्रकृतेः कृते प्रत्ययस्य अपेक्षा अस्ति अतः विभक्ति अपेक्षा अस्ति अतः विभक्ति समविव्याहारा अपेक्षया लोके अर्थबोधजनकत्वं राम इत्यस्य अस्ति तर्हि तदेव लक्षणं स्यात् एतत् संज्ञा फलभूत विभक्ति समविव्याहारापेक्षया लोके अर्थबोधजनकत्वम् अर्थवत्त्वम् एतादृशमेव लक्षणं कथं न कृतं न द्वयोपादानं किमर्थम् इति पूर्वपक्षिणा पूर्वपक्षः कर्तव्यः पूर्वपक्षिणा कः पूर्वपक्षः कर्तव्यः किं अयि भो भवल्लक्षणे न द्वयोपादानं कृतमस्ति न द्वयोपादानम् आवश्यकं नास्ति न द्वयोपादानम् आवश्यकं कथं नास्ति न द्वयोपादानम् अस्मात् कारणात् आवश्यकं नास्ति यतोहि प्रकृतेः प्रत्ययस्य अपेक्षा विभक्ति अपेक्षा तर्हि व्यक्तिसंविव्याहारापेक्षया लोके अर्थबोधजनकत्वं प्रकृतौ भवति इति कृत्वा एतत् एतादृशमेव लक्षणं भवेत् एतत् संज्ञा फलभूत व्यक्तिसंविव्याहारा व्यक्षैव लोके अर्थबोधजनकत्वम् अर्थवत्त्वम् एतादृश अर्थवत्त्व स्वीकारे रामादे अर्थवत्त्वं भविष्य अर्थवत्त्वा प्राप्ति संज्ञा भविष्यति कथं न द्वयोपादानं तर्हि उत्तरद्वयं वर्तते मूले अपरम् उत्तरं दत्तम् अत्र अपरम् उत्तरं दत्तम्
उत्तरद्वयं दातुं शक्यते। इदानीम् अत्र यत् उत्तरं दत्तं तत् शृण्वन्तु, पश्चात् मूले यत् उत्तरमस्ति तत् अपि तदपि वक्ष्यामः। इदानीं अत्र किम् उच्यते? अत्र उच्यते लिट्, लिह। लिट् इति अर्थात् लिह, धुक् अर्थात् दुह, दधि अर्थात् दधि, मधु अर्थात् मधु। अत्र लिट् धुक् दधि मधु विभक्ति लोपो भवति न, दधि मधु इत्यत्र समो नपुंसकात् इत्यनेन लोपो भवति, विभक्ति अपेक्षा नास्ति। विभक्ति अपेक्षा अस्ति किं? दधि मधु, दधि दधनि मधुनि मधुनि, स्वतः व्यक्ति अपेक्षा, व्यक्ति अपेक्षां विनैव अर्थबोधन कर्तुमस्ति। एवमेव दुह धुक् इत्यत्रापि व्यक्ति लुक् अस्ति हलङ्ग्यावो दीर्घात् श्रुतिस्पृक्तं हल्, लिट् इत्यत्रापि हलङ्ग्यावो दीर्घात् श्रुतिस्पृक्तं हल्। विभक्ति पूर्वापरि कणे व्यक्ति परः भवेदेव तदानीम् अहं स्वकीयमर्थं बोधयिष्यामि इति अपेक्षा नास्ति। इति अपेक्षा अस्ति किं? दधि मधु दुल् इत्यादि अस्ति, तदानीम् उच्यते यदि विभक्ति संपीप्य आरापेक्षयैव लोके अर्थविषयक बोधनकत्वम्। एतत् संज्ञा दधि मधु दुःख लिट् दुःख इत्यादयः इत्यादि चिकित्सिता प्रातिपदिक संज्ञा। तत्फलभूता व्यक्ति उत्पत्स्यमाना स्वाद् व्यक्ति, स्व उत्पत्स्यमाना स्वाद् व्यक्ति संपीप्य आरापेक्षयैव लोके अर्थबोधजनकत्वं नास्ति। अर्थबोध अतः अर्थवत्त्वं न स्यात्। अतः अर्थ एतेषां अर्थबोध अर्थवत्त्वं न स्यात्, अर्थवत्ता प्रातिपदिक संज्ञा न स्यात्, तर्हि एतेषां तावत् साधुत्वं न स्यात्। अतः एतेषां साधुत्वं यथा भवेत् तदर्थं नैद्वयोपादानम् अस्माभिः स्वीकर्तव्यं। यदा नैद्वयोपादानम् उत्तरपक्षी वदति यदा नैद्वयोपादानं तदानीं तावत् एतेषामपि तावत् एतेषु अपि अर्थवत्त्वम् आगतं भवति। कथं? तर्हि एतत् संज्ञा इदानीम् अस्माकं लक्षणं जातम्। एतत् संज्ञा फलभूत व्यक्ति इतर संविद्या नैद्वयोपादानं व्यक्ति इतर संविद्यापेक्षा लोके अर्थविषयक भोजनकत्वम् अर्थवत्त्वम्। एतत् संज्ञा दधि मधु लिट् धुक् इत्यादि चिकित्सिता प्रातिपदिक संज्ञा। तत्फलभूता व्यक्ति उत्पत्स्यमाना स्वाद् व्यक्ति, स्वाद् व्यक्ति इतरस्य अनपेक्षा अस्ति, विभक्ते अपेक्षा मास्तु, इतरस्य अनपेक्षा अस्ति। इतरस्य अनपेक्षया इतर घटपटाद्य संविद्यापेक्षया लोके अर्थविभोजनकत्वम् अस्ति। अस्मात् कारणात् अर्थवत्त्वम् आगतम्, अर्थवत्त्वात् प्रातिपदिकसंज्ञाया प्रातिपदिकसंज्ञा भविष्यति, तथा च लोके प्रयोगत्वं प्रयोगो भी भविष्यति। पूर्वपक्षः एवम् एवं भवति। यदि नैद्वयोपादानं न स्यात् तदानीम् अस्माकं लक्षणं किं भविष्यति? पूर्वपक्षी वदति कि अयि भो नैद्वयोपादानं किमर्थं? नैद्वयोपादानम् आवश्यकं नास्ति। कथं? व्यक्ति एतत् संज्ञा फलभूत व्यक्ति संविद्यारा पेक्षैव लोके अर्थबोधजनकत्वम् अर्थवत्त्वम् एतादृशमेव लक्षणं वक्तव्यम्। इदं तावल्लक्षणं रामः इत्यत्र सङ्घटते। एतत् संज्ञा राम इत्यस्य चिकित्सिता प्रातिपदिक संज्ञा। तत्फलभूता उत्पत्स्यमाना सुव्यक्ति तत्सम्पिप्यारापेक्षैव लोके अर्थबोधजनकत्वं राम इत्यस्य वर्तते। अतः राम इत्यत्र अर्थवत्त्वम् आगतम्, अर्थवत्त्वा प्रातिपदिक संज्ञा, प्रातिपदिकत्वात् स्वादय इष्टं विभक्ति सम्पिप्यारापेक्षैव लोके अर्थबोधजनकत्वम् इति अर्थवत्त्व स्वीकारेपि रामादेय प्रातिपदिक संज्ञा सिद्धा भवति। तर्हि नैद्वयोपादानं किमर्थं? तर्हि अत्र यत्र स्वादिप्रत्ययाः न सन्ति तत्र दोषः। नैद्वयोपादानं यदि उच्यते तर्हि विभक्ते अपेक्षा स्यात् न वा स्यात्, तदितरस्य अपेक्षा मास्तु। बुद्धं? किं? विभक्ते अपेक्षा स्यान् न वा स्यात् किन्तु तदितरस्य अपेक्षा मास्तु, तदितरस्य अपेक्षा नैव कर्तव्या, तदितरस्य अनपेक्षयैव लोके अर्थ यदा नैद्वयोपादानम्। इदा यदा नैद्वयोपादानं न क्रियते तदानीं व्यक्ति अपेक्षा अवश्यं स्यात्। व्यक्ति अपेक्षा स्यात् तर्हि दधि मधु लिट् दुःख इत्यादौ व्यक्ति अपेक्षा नास्ति, व्यक्ति अपेक्षया लोके अर्थबोधजनकत्वं नास्ति। अर्थ अतः अर्थवत्त्वात् अर्थवत्त्वं न भविष्यति प्रातिपदिक निरुक्तार्थवत्त्वं न स्यात्। दधि मधु लिट् दुःख इत्यादौ अर्थवत्त्वं न स्यात्, अतः नैद्वयोपादानं कृतमस्ति। बुद्धं न वा? एवं उत्तरपक्षिणा पूर्वं
पुनः एक बार पूर्वपक्षम शुण्वन्तु। पूर्वपक्षी जो अस्ति सा एवं वक्षति एवं वदिष्यति कि अयि भो एक अस्मिन् अस्मिन् उभय सूत्र साधारणार्थवत् लक्षणे अस्मिन् लक्षणे नेदोपादानं न कर्तव्यम्, अस्माकं लक्षणम् एवं कर्तव्यम्। एतत् संज्ञा फलभूत विभक्ति वदतु, एतत् संज्ञा फलभूत एतादृश लक्षण स्वीकारे रामादे रामादे अर्थवत्त्वं रामादौ रामादे अर्थवत्त्वं अर्थवत्त्वा प्राप्ति संज्ञा सुपपन्ना कथम एतत् संज्ञा राम इत्यस्य कृत्वा प्राप्ति संज्ञा तत्फलभूता व्यक्ति आगमनी स्वाद व्यक्ति स्वाद व्यक्ति संविप्यारापेक्षैव लोके अर्थ विषय बोधनकत्वं रामादे अस्ति, अतः लक्षणम् अर्थवत्त्वम् आगतम्, प्राप्ति संज्ञा अपि सिद्धा। नैदोपादानाभावेपि रामादे प्राप्ति संज्ञा सिद्धैव, पुनः नैदोपादानं किमर्थम् इति पूर्वपक्षी वदति। बुद्धं पूर्वपक्षी किं वदति? रामादे अस्ति अतः अर्थवत्त्वा प्राप्ति संज्ञा भविष्यति। बुद्धं तदानीम् उत्तरपक्षी किं वदति? अयि भो यदि यद्यपि रामादेः प्राप्ति संज्ञा सिद्धा भवद्भि यदुच्यत उच्यते तद् रामादौ रामादौ एव अर्थवत्त्वं गमिष्यति। दधि मधु लिट दुःख इत्यादौ दोषः यतो हि इदानीम् अस्माभिः नेदोपादानं न क्रियते तर्हि अस्माकं लक्षणं तत् सर्वं वक्तव्यम्। अस्माकं लक्षणम् एतत् संज्ञा फलभूत विभक्ति संविप्यारापेक्षया लोके अर्थ विषयक बोध जनकत्वम् अर्थवत्त्वम् इति अस्माकं लक्षणं निष्पन्नम्। अस्माकम् इदं लक्षणं तावत् दधि मधु लिट दुःख इत्यत्र न गच्छति, अर्थवत्त्वं न गच्छति। यतो हि एतत् संज्ञा दधि मधु लिट दुःख इत्यादि चिकित्सा प्राप्ति संज्ञा तत्फलभूता व्यक्तिया उत्पत्समाना स्वाद व्यक्ति स्वाद व्यक्ति संविप्यारापेक्षया संविप्यारस्य अपेक्षा नास्ति। स्वाद व्यक्ति संविप्यारापेक्षया व लोके अर्थबोधजनकत्वं नास्ति। स्वाद व्यक्तिं विना इव लोके अर्थ विषय बोधजनकत्वं दधि मधु लिट दुःख इत्यादि वर्तते। अतः तावत् अत्र व्यक्ति संविप्यारापेक्षया अपेक्षा नास्ति इति कृत्वा अपेक्षा यदा भविष्यति तदानीम् एव अर्थत्वं भविष्यति। यदि नैदोपादानं न क्रियते तदानीमेव अर्थत्वम् आगं भविष्यति। नैदोपादानं यदा न भविष्यति तदानीं कदा अर्थत्वं? यदा विभक्तेः अपेक्षा स्यात्। विभक्तेः अपेक्षा दधि मधु इत्यादौ नास्ति, दधि मधु लिट दुःख इत्यादौ नास्ति। अतः अत्र अर्थवत्त्वं न स्यात्। अत्र अर्थवत्त्वं यथा भवेत् तदर्थं नैदोपादानं कर्तव्यं। यदा नैदोपादानं क्रियते तदानीम् अस्माकं न दोषः। इदानीम् अस्माकं लक्षणे नैदोपादाने सति लक्षणं जातम् एतत् संज्ञा फलभूत व्यक्तितर संविप्यारानपेक्षया लोके अर्थविषयक बोधजनकत्वम् अर्थवत्त्वम्। इदानीम् एतत् संज्ञा दधि मधु लिट दुःख इत्यादि चिकित्सा प्राप्ति संज्ञा तत्फलभूता व्यक्ति उत्पत्समाना स्वाद व्यक्ति तदितर घटपटादि घटपटादि संविप्यारानपेक्षैव लोके अर्थ विषयक बोधजनकत्वं दधि मधु लिट दुःख इत्यादि वर्तते। अतः अर्थवत्त्वम् आगतम्, अर्थवत्त्वा प्राप्ति संज्ञा सर्वमिष्टं सिद्धं भवति। नैदोपादाने सति सर्वमिष्टं सिद्धं भवति। अत्र अर्थवत्त्वम् अपेक्षितम्, अपेक्षितम् अर्थवत्त्वम् अत्र दधि मधु लिट दुःख इत्यत्र समागतम्। बुद्धं बुद्धम् अग्रे चलामः या एतत् अभ्यस्य आगच्छन्तु तद् ततः अग्रे चलामः। क पक्षति अस्य प्रश्नः अवगतः? अस्य प्रश्नः अवगतः? पुनः प्रश्नः करोतु। प्रश्नः अवगतः कि रामादौ विभक्ति संविप्य नैदोपादानं न क्रियते तर्हि राम इत्यत्र अर्थवत्त्वम् आगतं, दधि मधु लिट दुःख इत्यत्र अर्थवत्त्वं नागतम् इति कथम् अर्थवत्त्वम् अत्र आगतं, कथं तत्र नागतम् इति कः उत्तरं दास्यति? इदानीम् उज्ज्वला दास्यति। शृणोतु माइक् मध्ये वदतु, तर्हि सर्वे श्रुष्यन्ति। यदा नयद्वयोपादानं न क्रियते तदा अस्माकं लक्षणं भवति एतत् संज्ञा फलभूत
विरक्ति समभिव्याहारापेक्षया लोके अर्थ विषयक बोध जनकत्वम अर्थवत्त्वम् इति रामादौ अत्र राम शब्दस्य एतत् संज्ञा राम इति शब्दस्य संज्ञा चिकीर्षिता प्रातिपदिक संज्ञा तत्फलभूताभ्यक्ति उत्पत्स्यमाना स्वाद्विभक्ति तत्संभिव्याहारापेक्षया लोके अर्थ विषयक बोध जनकत्वम् अस्ति यत्र राम इत्यत्र विभक्ति संभिव्याहारस्य अपेक्षा अस्ति न कि अयं प्रत्ययः मम परः स्यात् तदानीम् अहं लोके स्वकीयमर्थं बोधयिष्यामि अतः राम इत्यत्र व्यक्ति संभिव्याहारापेक्षया लोके अर्थ विषयक बोध जनकत्वम् अस्ति अतः अर्थवत्त्वम् आगतम् अर्थवत्त्वम् आगतं चेत् प्रातिपदिक संज्ञा भवति इष्टं सिद्धं भवति लट् हाँ नै द्वयपारान विनापि राम इत्यत्र अर्थवत्त्वम् आगतम् यदा न किन्तु दधि मधु इत्यत्र नास्ति हा कथं तत् वदतु दधि मधु इत्यत्र एतस्य संज्ञा अत्र दधि मधु लेट् धूप इत्यादि संज्ञा चिकीर्षिता चिकीर्षिता प्रातिपदिक संज्ञा एवं वक्तव्यं प्रातिपदिक संज्ञा तत्फलभूत विभक्ति आगा उत्पत्स्यमाना स्वादि विभक्ति तत् समभिव्याहार अत्र नियम अत्र अस्माकं लक्षणम् अस्ति तत् समभिव्याहारापेक्षया लोके अर्थवत्त्वं कर्तुं दधि मधु इत्यत्र फलज्ञाभ्य दीर्घातरेण सूत्रेण लुक् भवति अतः स्वपूर्णपुंसकः और अर्थ संज्ञाभ्य दीर्घा लिट् दुक् इत्यत्र संज्ञाभ्य दीर्घा और दधि मधु स्वपूर्णपुंसकः अतः अत्र समभिव्याहारस्य अपेक्षा नास्ति किन्तु अर्थवत्त्वम् इष्टमस्ति तदानीं प्रातिसंज्ञा भविष्यति बुद्धं अरे रामः तदानीं तु रामः इत्यत्र तु अपेक्षा अस्ति व्यक्ति भविष्यति तदानीमेव तु लोके प्रयोगः भविष्यति दधि मधु साक्षात् लोके प्रयोगः भवति किन्तु रामः राम इत्यस्य साक्षात् लोके प्रयोगः न भवति बुद्धम् इदानीम् अपरं समाधानं शृण्वन्तु आम् एतदपि वक्तुं शक्यते यदा लक्षणे अस्ति अपरं च उत्तरमस्ति यत् नयोदोपादानं किमर्थं तर्हि अपरम् उत्तरं वर्तते कि अधातुपरुदासः तावत् यदि नयोदोपादानं न क्रियते तर्हि अप्रत्यय अधातुपरुदासः व्यर्थः स्यात् कथं तदानीम् उच्यते यत् अहन् अधातु इत्यस्य प्रयोजनं किम् अहन् अप्रत्यान्त इत्यस्य प्रयोजनं किं हर्षु करोसि प्रकृतिप्रत्ययविशिष्टस्य प्रातिपदिक संज्ञा मा भू अप्रत्यान्त इति प्रकृतिप्रत्ययविशिष्टस्य अप्रत्यान्त इति अधातु किमर्थं दत्तम् अधातु इति कथं दत्तम् अहन् इत्यत्र अहन् इत्यस्य प्रातिपदिक संज्ञा मा भू एतदर्थम् अधातु इति पदं दत्तम् अधातु इति पदं कथं दत्तम् अहन् इत्यस्य प्रातिपदिक संज्ञा मा भू अधातु इत्यस्य प्रयोजनम् अस्ति न अप्रत्यय इत्यस्य प्रयोजनं किमस्ति प्रकृतिप्रत्ययविशिष्टस्य प्रातिपदिक संज्ञा मा भू तदानीम् उच्यते अयि भो इदानीं भवद्भिः यद् लक्षणं कृतं तेन अधातुपरिदासः व्यर्थः स्यात् अप्रत्यान्तपरिदासः व्यर्थः स्यात् कथं तर्हि पश्यन्तु इदानीम् अस्माकं किं लक्षणं नयद्वयोपादानाभावे अस्माकं किं लक्षणं एतत् संज्ञा तर्हि पश्यन्तु एतत् संज्ञा अहन् इत्यस्य अहन् इत्यत्र हर्षु करोसि इत्यत्र अर्थवत्त्वम् अपेक्षितम् अस्ति न वा अस्ति अत एव निषेधः अर्थवत्त्वात् प्रातिसंज्ञा प्राप्ति तदर्थं निषेधः यदि अर्थवत्त्वं स्वतः एव न स्यात् तर्हि अधातु व्यर्थः अप्रत्यान्तः व्यर्थः बुद्धम् अधातु अप्रत्यान्तपरिदासः कथं सार्थकः स्यात् यदि अर्थवत्त्वात् प्रातिसंज्ञा प्राप्तिः स्यात् तर्हि अर्थवत्त्वम् अपेक्षम् अर्थवत्त्वम् अपेक्षितमस्ति कस्य अहन् इत्यस्य तदर्थम् अधातुपरिदासः
अप्रत्यांत परिदास हरिषु इत्यत्र अर्थवत्तम अपेक्षितम न अपेक्षितम तस्मादेव प्रातिपदिक अर्थवत्तम अपेक्षितम तस्मादेव प्रातिपदिक संज्ञा इदानीं पश्यन्तु एतत् संज्ञा अनित्यस्य चिकीर्षिता प्रातिपदिक संज्ञा एतत् संज्ञा अनित्यस्य चिकीर्षिता प्रातिपदिक संज्ञा तत्फलभूता व्यक्ति साध व्यक्ति साध व्यक्ति साध व्यक्ति संविप्यारापेक्षा अस्ति अनित्यस्य अनित्यस्य प्रयोगः लोके भवति वा स्वाद व्यक्ति संविप्यारापेक्षा नास्ति स्वाद व्यक्ति संविप्यारापेक्षैव लोके अर्थ विषयक बोधजनकत्वम् अनित्यस्य नास्ति नास्ति चेत् अर्थवत्त्व अभावादेव प्राप्ति संज्ञाया अप्राप्ति तदर्थम् अधातु परिदास व्यर्थ स्यात् अधातु परिदास किमर्थ कृतः अधातु परिदास व्यर्थ स्यात् बुद्धम् एवमेव अप्रत्यान्त परिदास अप्रत्यान्त हरिषु करोषि इत्यत्र इत्यस्य प्रातिपदिक संज्ञा न स्यात् अर्थवत्त्वा प्राप्ति संज्ञा या प्राप्ति सा प्रातिपदिक संज्ञा न स्यात् तदर्थम् अप्रत्यान्त परिदास दत्त अस्ति अप्रत्यान्त इति तावत् निषेधः दत्तः अस्ति तर्हि इदानीं पश्यन्तु एतत् संज्ञा हरिषु करोषि इत्यस्य चिकीर्षिता प्रातिपदिक संज्ञा तत्फलभूता व्यक्ति उत्पत्स्यमाना स्वाद व्यक्ति संविप्यारापेक्षैव लोके अर्थ विषयक बोधजनकत्वं हरिषु इत्यस्य अस्ति किं स्वाद व्यक्ति अपेक्षा अस्ति किं लोके अर्थ विषयक बोध अर्थवत्त्वं नास्ति स्वाद व्यक्ति संविप्यारापेक्षया लोके अर्थ बोधजनकत्वं नास्ति हरिषु इत्यस्य स्वतः एव प्रयोगः भवति अहरित्य स्वतः एव प्रयोगः भवति व्यक्ति संविप्यारस्य अपेक्षा नास्ति अतः अर्थवत्त्वाभावादेव प्रातिपदिक संज्ञाया प्राप्तिर्नास्ति तदर्थम् अधातु परिदास यो हि कृतः अप्रत्यान्त परिदास प्रत्यान्त परिदास यो हि कृतः स व्यर्थ स्यात् तन्माभूत् तत्सार्थकः भवेत् इति एतदर्थं नये द्वयोपादानं यदा नये द्वयोपादानं क्रियते तदानीम् अहन् काण्डे हर्षु करोषि तत्र अर्थवत्त्वम् आगतं भवति कथं यदा नये द्वयोपादानं तदानीम् अस्माकं किं लक्षणम् इदानीम् एतत् लक्षणं जातम् एतादृशलक्षणं स्वीकारे अहन् हरिषु करोषि काण्डे इत्यादौ अर्थवत्त्वम् आगतं कथम् एतत् संज्ञा अहन् इत्यस्य चिकीर्षिता प्रातिपदिक संज्ञा तत्फलभूता व्यक्ति तद् इतर घटपटादि घटपटादि संविप्यारा अनपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अस्ति न वा अर्थवत्त्वम् आगतम् अर्थवत्त्वात् प्रातिपदिक संज्ञाया प्राप्ति तदर्थम् अधातु प्रत्यान्त परिदासः सार्थकः भवति बुद्धम् अत एव नये द्वयोपादानम् उत्तरद्वयं यतः तदर्थं न कर्तव्यं भवति आं तदपि तर्हि पूर्वपक्षी पुनः कर्तुं शक्यते कि यथा भवद्भिः तावत् प्रत्ययपरिदासः न कर्तव्यो भवति इति कृत्वा लाघवमस्ति श्रूयतां यदा प्रत्ययपरिदासो न कर्तव्यो भवति इति कृत्वा अस्माकम् अस्मन् मते लाघवम् अस्मात् कारणात् उभयसूत्रसाधारणम् अर्थवत्त्वम् अस्माभिः स्वीक्रियते तर्हि अधात्परिदासः अपि न कर्तव्यो भवति प्रत्यान्तपरिदासो न कर्तव्यो भवति इत्यपि लाघवमस्ति अतः तावत् तदेव लक्षणं भवेत् तदानीम् उच्यते अयि भो भगवता पाणिनिना अधातुः अप्रत्ययः प्रत्यान्तपरिदासार्थमेव अप्रत्ययः कृतः अस्ति एकम् अप्रत्ययपदं दत्तमस्ति प्रत्ययद्वयं न दत्तं नास्ति अतः प्रत्ययपरिदासः कथञ्चित् विफलः स्यात् तर्हि अपाणिनीयत्वापत्तिर्दोषः नास्ति किन्तु यदि अधातुपरिदासः व्यर्थः स्यात् अप्रत्यान्तपरिदासः व्यर्थः स्यात् तदानीं भगवतः पाणिनौ तावत् आपत्तिः स्यात् पततो हि भगवता पाणिनिना एतादृशं सूत्रं लिखितमस्ति अतः धातुपरिदासस्य प्रत्यान्तपरिदासस्य विफलत्वं कर्तुं न शक्यते प्रत्ययपरिदासस्य विफलत्वं कर्तव्यम् आवृत्तिः न कर्तव्या भवति इति कृत्वा लाघवमस्ति बुद्धम् अतः भगवतः पाणिनिः प्रामाण्यात् एतादृशमेव अर्थत्वम् अस्माभिः अङ्गीकर्तव्यं नयद्वयघटितमेव अर्थवत्त्वम् अस्माभिः चिकीर्षितम् अस्ति भगवतः पाणिनिः प्रामाण्यात् बुद्धम् प्रत्यान्तपरिदासः कर्तव्यमेव सत्यं सत्यम् आं तदपि उत्तरमागतं तदपि अहं सत्यं सत्यं कि अहं
अत्र तावत् दोषः हर्षु करोषि तत्र मास्तु दधि मधु इत्यादौ तु दोषः अस्त्येव अतः तद् धिया तावत् अहं साधुक्तं साधुक्तं भवत्या अतः दधि मधु इत्यादौ तु दोषः स्यादेव अतः धने द्वयपादं तु अस्माभिः कर्तव्यमेव कर्तव्यमेव अहम् इति नागेशाशय हा अतः तत् प्रयोजनानि मूले तु तदेव दत्त मूले यद् मया उच्यते इदानीम् अहङ्काण्डे प्रत्ययपुरुषः किन्तु लक्षणे तावत् तद् अत एव दत्तं यद् अनया उक्तम् अनया यदुक्तं तदर्थं तदिमतुल्यते दुःख इति परिष्कारे दत्तं तत्सर्वम् एतद् हार्दं भावम् आदाय एव तावत् परिष्कारे तद् दत्तं तदिमतुल्यते दुःख इत्यतः दोषः स्यादेव अतः इदानीम् एतत् सर्वम् अभ्यस्य आगच्छन्तु पुनः अग्रे चलामः हा एतत् मन्ये दश निमेषात्मकः कालः अपेक्षितः अत्र अत्र तर्हि चत्वारः सज्जिताः भवन्तु द्वे बालिके द्वौ च बालकौ तर्हि अत्र इदानीम् एतदेव स्यात् अतः इदानीं पुनः अभ्यस्य भवन्तः आगच्छन्तु इदानीम् अर्थात् परिष्कारः अस्माभिः तावत् पाठितः अतः एतदेव उक्त्वा विरमामि भवद्भ्यः सर्वेभ्यः